नमो नमः। नमो नमः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां स्वागतम्। इदानीं वयं पूर्वतन पाठस्य पुनस्मारणं कुर्मः। आसीत् एकवचनम्, आसन् बहुवचनम्। अहम् एकवचने वदामि, भवन्तः बहुवचने परिवर्तनं कुर्वन्तु। बालकः विद्यालये आसीत्। बालकाः विद्यालये आसन्। कर्मकरः वाटिकायाम् आसीत्। कर्मकराः वाटिकायाम् आसन्। गृहिणी मन्दिरे आसीत्। गृहिण्यः मन्दिरे आसन्। गृहिण्यः मन्दिरे आसन्। गृहिण्यः मन्दिरे आसन्। बालिका क्रीडाङ्गणे आसीत्। बालिकाः क्रीडाङ्गणे आसन्। महिला गृहे आसीत्। महिलाः गृहे आसन्। फलं वृक्षे आसीत्। फलानि वृक्षे आसन्। मीनः नद्याम् आसीत्। मीनाः नद्याम् आसन्। कर्मकरी मार्गे आसीत्। कर्मकर्यः मार्गे आसन्। कर्मकर्यः मार्गे आसन्। कर्मकर्यः मार्गे आसन्। उत्तमम्। एवमेव आसम् आस्म। आसम् एकवचनम्, आस्म बहुवचनम्। पुनः एकवचने अहं वदामि, बहुवचने परिवर्तनं कुर्वन्तु। अहं गृहे आसम्। वयं गृहे आस्म। अहं नगरे आसम्। वयं नगरे आस्म। अहं मन्दिरे आसम्। वयं मन्दिरे आस्म। अहं चित्रमन्दिरे आसम्। वयं चित्रमन्दिरे आस्म। अहं मार्गे आसम्। वयं मार्गे आस्म। अहं क्रीडाङ्गणे आसम्। वयं क्रीडाङ्गणे आस्म। अहं शालायाम् आसम्। वयं शालायाम् आस्म। अहं नगर्याम् आसम्। वयं नगर्याम् आस्म। सुधाखण्डः। अहं सुधाखण्डेन लिखामि। दन्तकूर्चः। दन्तकूर्चेण दन्तधावनं कुर्मः। दण्डः। दण्डेन अहं न ताडयामि। चषकः। जलं पिबतु। चषकेण जलं पिबति। शर्करां खादतु। चमसेन शर्करां खादति। हस्तः। हस्तेन स्पर्शं करोमि। चषकः चषकेण, चमसः चमसेन, हस्तः हस्तेन, सुधाखण्डः सुधाखण्डेन, दण्डः दण्डेन, दन्तकूर्चः दन्तकूर्चेण, तेन स्पर्शं करोमि। चमसेन शर्करां खादति। कथम्?
अहम् कंकतेन केशप्रसादनं करोमि। करवस्त्रम् करवस्त्रेण मार्जनं करोमि। कंदुकम् बालाः कंदुकेन क्रीडन्ति। उपनेत्रम् उपनेत्रम् उपनेत्रेण पश्यामि। कंदुकम् कंदुकेन पुस्तकम् पुस्तकेन उपनेत्रम् उपनेत्रेण। अहम् छुरिकया फलं कर्तयामि। मापिका वयं मापिकया मापनं कुर्मः। कुञ्चिका तालः अहं कुञ्चिकया तालं उद्घाटयामि। माला मालया अलंकारं कुर्मः। कुञ्चिका कुञ्चिकया माला मालया मापिका मापिकया पत्रिका पत्रिकया। कर्तरी अहम् कर्तर्या कर्तयामि। अंकनी अंकन्या चित्रं लिखामः। दर्वी दर्व्या परिवेषणं करोति। लेखनी लेखन्या लिखामः। मार्जनी मार्जन्या मार्जयामः। द्रोणी द्रोण्या जलं नयामः। कर्तरी कर्तर्या अंकनी अंकन्या लेखनी लेखन्या घटी घट्या मार्जनी मार्जन्या दर्वी दर्व्या द्रोणी द्रोण्या। हम पत्रं दर्शयामि। कृष्णः कृष्णेन रामः रामेण गोविन्दः गोविन्देन। भवन्तः दृष्ट्वा वदन्तु। कृष्णः कृष्णेन लेखकः लेखकेन चषकः चषकेन पाठः पाठेन कलशः कलशेन दन्तकूर्चः दन्तकूर्चेन चमसः चमसेन स्यूतः स्यूतेन फलं फलेन फलं फलेन फलं फलेन मस्तकं मस्तकेन रमा रमया रमा रमया रमा रमया राधा राधया सीता सीतया मापिका मापिकया पत्रिका पत्रिकया संचिका संचिकया माला मालया धुरिका धुरिकया छुरिका छुरिकया छुरिका छुरिकया पार्वती पार्वत्या रमा
रमया। राधा राधया। सीता सीतया। मापिका मापिकया। पत्रिका पत्रिकया। पेटिका पेटिकया। संचिका संचिकया। माला मालया। भगिनी भगिन्या। द्रोणी द्रोण्या। अंकनी अंकन्या। लेखनी लेखन्या। घटी घट्या। कूपी कूप्या। इदानीं वयम् एतेषां शब्दानां उपयोगं कृत्वा वाक्यं रचयामः। भवान् वदतु। सः लेखन्या लिखति। उत्तमम्। अहं चमसेन शर्करां खादामि। सः दन्तपूर्चेण दन्तधावनं करोति। सा कन्दुकेन क्रीडति। अहं दण्डेन न क्रीडामि। उत्तमम्। सीता उपनेत्रेण पश्यति। अहं हस्तेन कार्यं करोमि। शिक्षिका मार्जन्या मार्जयति। अहं चषकेण जलं पिबामि। अर्चकः मालया देवम् अलङ्करोति। वयं सुधाखण्डेन लिखामः। एषा लेखन्या पत्रं लिखति। जनाः घट्या समयं जानन्ति। उत्तमम्। अहं लोकयानेन नगरं गच्छामि। बालिका द्विचक्रिकया विद्यालयं गच्छति। जनाः त्रिचक्रिकया सञ्चारं कुर्वन्ति। सचिवाः विमानेन विदेशं गच्छन्ति। बालकः नौकया गच्छति। लोकयानं लोकयानेन। द्विचक्रिका द्विचक्रिकया। त्रिचक्रिका त्रिचक्रिकया। विमानं विमानेन। नौका नौकया। इदानीं भवन्तः कथं गच्छन्ति वदतु। अहं लोकयानेन गच्छामि। उत्तमं। भवती वदतु। अहं लोकयानेन विद्यालयं गच्छामि। समीचीनं। भवान् किं करोति? अहं त्रिचक्रया गच्छामि। त्रिचक्रिकया गच्छामि। त्रिचक्रिकया गच्छामि। भवान्? अहं त्रिचक्रिकया क्रीडाङ्गणं गच्छामि। उत्तमं। भवती? अहं विमानेन दिल्लीनगरं गच्छामि। उत्तमम्। अहं नौकया देशान्तरं गच्छामि। उत्तमम्। अहं द्विचक्रयानेन शालां गच्छामि। द्विचक्रिकया? अहं द्विचक्रिकया शालां गच्छामि। इदानीं वयम् अन्यमेकम् अभ्यासं कुर्मः। कूर्चः। कूर्चेण अहं चित्राणि लिखामि। कूर्चः कूर्चेण। वदन्ति वा इदानीं? कूर्चः कूर्चेण अहं चित्राणि लिखामि। कुञ्चिका कुञ्चिकया अहं तालम् उद्घाटयामि। उट्टङ्कनयन्त्रम् उट्टङ्कनयन्त्रेण अहम् उट्टङ्कनं करोमि। कर्तरी कर्तर्या अहं कागदं कर्तयामि। विमानं विमानेन अहं सञ्चारं करोमि। स्यूतः स्यूतेन अहं वस्तूनि आनयामि। लेखनी लेखन्या अहं अक्षराणि लिखामि। द्विचक्रिका द्विचक्रिकया अहं विद्यालयं गच्छामि। लोकयानं लोकयानेन अहं प्रयाणं करोमि। दण्डः दण्डेन अहं शुनकं ताडयामि। तुला तुलया अहं वस्तूनि तोलयामि। दूरवाणी दूरवाण्या
अहम् शब्दद्वयं वदामि, भवन्तः वाक्यं रचयन्तु। व्याधः बाणः, भवान् वदतु। व्याधः बाणेन व्याघ्रं मालयति। शिक्षकः सुधाखण्डः, शिक्षकः सुधाखण्डेन लिखति। लोहकारः मुद्गरः, लोहकारः मुद्गरेण ताडयति। अर्चकः माला, अर्चकः मालया देवम् अलङ्करोति। सुरेशः कुञ्चिका, सुरेशः कुञ्चिकया तालम् उद्घाटयति। उत्तमम्। जनाः वाहनम्, जनाः वाहनेन सञ्चरन्ति। सौचिकः कर्तरी, सौचिकः कर्तर्या कागदं कर्तयति। माता वेलनी, माता वेलन्या रोटिकां करोति। सैनिकः गदा, सैनिकः गदया शत्रुं मारयति। पिता स्यूतः, पिता स्यूतेन वस्तूनि आनयति। उत्तमम्। वर्णकारः कूर्चः, वर्णकारः कूर्चेन चित्रं लिखति। सर्वे जिह्वा, सर्वे जिह्वया रुचिम् आस्वादयन्ति। वरलक्ष्मी। ओ अहो इन्द्राक्षि आगच्छतु, उपविशतु। सर्वं कुशलं किम्? सर्वं कुशलं। किं करोति भवती? अहं पाकं करोमि। कः विशेषः? अद्य बान्धवाः आगच्छन्ति, अतः विशेषः पाकः। एवं वा, भवती किं किं करोति? अहम् आलुकेन व्यञ्जनं करोमि, कूष्माण्डेन क्वथितं करोमि। बहु मरीचिकाः सन्ति खलु, मरीचिका किं करोति भवती? एषा महामरीचिका, एषा कटुः नास्ति। एवं एतया भर्जं करोमि। भवती रोटिकां न करोति वा? करोमि, रोटिकया सह दालमपि करोमि। किमपि मधुरं करोमि? पायसं करोमि। पायसं वा, घृतेन पायसस्य रुचिः अधिका भवति। इदानीं वदतु, अहं किं साहाय्यं करोमि? साहाय्यं किमपि मास्तु भोः, मया सह सम्भाषणं करोतु, पर्याप्तं। तर्हि भवती एव सर्वं करोतु, अहं सर्वेषां रुचिं पश्यामि। अहम् इदानीम् एकां कथां वदामि, भवन्तः सर्वे सावधानेन शृण्वन्तु। पूर्वं कलिङ्गदेशम् अशोकमहाराजः पालयति स्म। एकदा सः मन्त्रिणा सह विहारार्थं बहिर्गतवान् आसीत्। तत्र मार्गे कञ्चित् बौद्धभिक्षुं सः दृष्टवान्। सः भिक्षोः समीपं गतवान्, भक्त्या तस्य पादारविन्दयोः शिरः स्थापयित्वा नमस्कारं कृतवान्, भिक्षुः आशीर्वादं कृतवान्। परन्तु एतत् सर्वमपि तस्य मन्त्री आश्चर्येण पश्यन् आसीत्। एतद् तस्मै न अरोचत। सः महाराजं पृष्टवान्, भोः महाराज, भवान् एतस्य राज्यस्य चक्रवर्ती अस्ति, भवान् किमर्थं तस्य पादारविन्दयोः शिरः स्थापितवान् इति। तदा महाराजः किमपि न उक्तवान्, मौनं हसितवान्। कानिचन दिनानि अतीतानि। एकदा अशोकः मन्त्रिणम् उक्तवान्, भोः मन्त्रिन्, भवान् इदानीमेव गत्वा एकस्य अजस्य, एकस्य व्याघ्रस्य, एकस्य मनुष्यस्य शिरः आनयतु। तदा मन्त्री अरण्यं गतवान्, एकस्य व्याघ्रस्य शिरः आनीतवान्, मांसापणं गतवान्, तत्र एकस्य अजस्य शिरः आनीतवान्, तथा एव श्मशानं गतवान्, तत्र एकः मनुष्यः मृतः आसीत्, तस्य शिरः अपि आनीतवान्, महाराजाय दत्तवान्। महाराजः उक्तवान्, भोः एतत् सर्वमपि भवान् नीत्वा विक्रीय आगच्छतु। मन्त्री विपणिं गतवान्, तत्र कश्चन मांसभक्षकः अजस्य शिरः क्रीतवान्, अन्यः कश्चन अलङ्कारप्रियः व्याघ्रस्य शिरः क्रीतवान्, परन्तु मनुष्यस्य शिरः
कोपि न क्रीतवान् अनन्तरं मन्त्री निराशया महाराजस्य समीपम् आगत्य निवेदितवान् महाराजः उक्तवान् भवतु भवान् एतद् शिरः दानरूपेण ददातु इति पुनः मन्त्री विपणिं गतवान् तत्र सर्वान् उक्तवान् भोः एतद् शिरः दानरूपेण ददामि स्वीकुर्वन्तु स्वीकुर्वन्तु इति परन्तु कोऽपि न स्वीकृतवान् मन्त्री आगत्य महाराजं सर्वं निवेदितवान् महाराजः उक्तवान् इदानीं ज्ञातवान् खलु यावत् जीवामः तावदेव मनुष्यस्य शरीरस्य महत्त्वं भवति जीवाभावे मनुष्यशरीरं व्यर्थं भवति तदा शिरसः अपि महत्त्वं न भवति अतः जीवितकाले एव वयं यदि सज्जनानां श्रेष्ठानां पादारविन्दयोः शिरः संस्थाप्य आशीर्वादं स्वीकुर्मः तर्हि जीवनं सार्थकं भवति एतत् श्रुत्वा मन्त्री समाहितः अभवत् कथायाः अर्थं ज्ञातवन्तः खलु धन्यवादः नमो नमः नमो नमः नमो नमः संस्कृतभाषाशिक्षणे भवतां सर्वेषां स्वागतं वयं तृतीयाविभक्तेः अभ्यासं कृतवन्तः इदानीं कानिचन वाक्यानि वदामः अहं वाक्यं वदामि भवन्तः तत्र तृतीयाविभक्तिं योजयन्तु रामः सुधाखण्डः लिखति रामः सुधाखण्डेन लिखति एवं तत्र तृतीयाविभक्तिं योजयन्तु सः बाणः ताडयति बाणेन ताडयति वर्णकारः कूर्चः लिखति वर्णकारः कूर्चेन लिखति सुरेशः कुञ्चिका उद्घाटयति सुरेशः कुञ्चिकया उद्घाटयति नन सः कुञ्चिकया उद्घाटयति वदन्तु सः कुञ्चिकया उद्घाटयति माता कलशः आनयति माता कलशः आनयति जनाः वाहनं गच्छन्ति जनाः वाहनेन गच्छन्ति एषः अङ्कनी लिखति एषः अङ्कन्या लिखति भवन्तः चमसेन किं किं कुर्वन्ति भवती वदतु अहं चमसेन अन्नं खादामि अहं चमसेन शर्करं खादामि अहं चमसेन मधुरं खादामि अहं चमसेन औषधं पिबामि छुरिकया किं किं कुर्वन्ति अहं छुरिकया फलं कर्तयामि अहं छुरिकया मालां कर्तयामि अहं छुरिकया शाखं कर्तयामि अहं छुरिकया कागदं कर्तयामि अहं छुरिकया सस्यं कर्तयामि छुरिकया अहं छुरिकया सस्यं कर्तयामि गुडेन किं किं कुर्वन्ति गुडेन पायसं कुर्वन्ति अहं गुडेन मिष्टान्नं करोमि पुनः वदतु अहं गुडेन मिष्टान्नं करोमि गुडेन औषधं कुर्वन्ति भवान् कथं विद्यालयं गच्छति अहं द्विचक्रिकया विद्यालयं गच्छामि भवान् कथं गच्छति अहं त्रिचक्रिकया विद्यालयं गच्छामि अहं नौकया गच्छामि अहं विमानया गच्छामि वदतु अहं विमानया शालां विमानेन शालां गच्छामि अहं कर्णाभ्यां शृणोमि अहं नेत्राभ्यां पश्यामि अहं पादाभ्यां चलामि अहं हस्ताभ्यां कार्यं करोमि भवान् कर्णाभ्यां किं करोति अहं कर्णाभ्यां सङ्गीतं शृणोमि भवान् किं करोति अहं कर्णाभ्यां वेदं शृणोमि
करोति अहम् कर्णाभ्याम् वेदघोषं श्रुणोमि भवान् नेत्राभ्याम् किं पश्यति अहम् नेत्राभ्याम् फलं पश्यामि अहम् नेत्राभ्याम् वृक्षं पश्यामि अहम् नेत्राभ्याम् चित्रं पश्यामि उत्तमम् अहम् हस्ताभ्याम् कार्यं करोमि अहम् अन्तः आगच्छामि वा किमर्थं विलम्बेन आगतवान् पादाभ्याम् आगतवान् अतः विलम्बः जातः अस्तु उपविशतु अहम् सन्तोषेण पाठं पठामि भवन्तः सन्तोषेण पाठं पठन्ति वा अहम् आनन्देन सम्भाषणं करोमि भवन्तः आनन्देन सम्भाषणं कुर्वन्ति वा अस्तु आनन्देन सम्भाषणं कुर्मः पिता प्रीत्या पुत्रीं पालयति माता सहनया पुत्रं पोषयति भक्तः भक्त्या देवं नमति कृषकः कष्टेन कार्यं करोति एवं संतोषः संतोषेण आनन्दः आनन्देन कष्टं कष्टेन सुखं सुखेन प्रीतिः प्रीत्या दया दया दयया दया दयया करुणा करुणया संतोषः संतोषेण इदानीं एतेषां शब्दानां उपयोगं कृत्वा वाक्यं रचयन्तु भवती वदतु अहं संतोषेण गृहं गच्छामि संतोषेण अहं संतोषेण गृहं गच्छामि अहं आनन्देन निद्रां करोमि अहं भयेन वनं गच्छामि अहं उत्साहेन गीतं गायामि अहं क्लेशेन गणितं करोमि अहं कष्टेन पाठं पठामि अहं दुःखेन वैद्यालयं गच्छामि अहं संतोषेण क्रीडामि संतोषेण क्रीडामि अहं संतोषेण क्रीडामि अहं भक्त्या प्रार्थयामि उत्तमम् अहं उत्साहेन भोजनं करोमि अहं श्रद्धया संगीताभ्यासं करोमि अहं सुखेन दूरदर्शनं पश्यामि अहं उत्साहेन कलहं करोमि कलहं करोति अहं भक्त्या देवं नमामि मञ्जुनाथ उत्तिष्ठतु गच्छतु अनन्त उत्तिष्ठतु भवान् मञ्जुनाथेन सह गच्छतु अनन्तः केन सह गतवान् आगच्छतु अनन्त मञ्जुनाथेन सह आगतवान् अनन्तः केन सह आगतवान् नित्यानन्दः जीवोत्तमेन सह सम्भाषणं करोति नित्यानन्दः केन सह सम्भाषणं करोति नित्यानन्दः जीवोत्तमेन सह सम्भाषणं करोति भवान् केन सह सम्भाषणं करोति अहं श्रीकान्तेन सह सम्भाषणं करोमि भवान् केन सह आगतवान् अहं मञ्जुनाथेन सह आगतवान् अश्विनी शिल्पया सह सम्भाषणं करोति उत्तिष्ठतु आप्ता अंशया सह नृत्याभ्यासं करोति उत्तिष्ठतु अहल्या दीपिकया सह चित्रमन्दिरं गच्छति उत्तिष्ठतु मिथिला अश्विन्या सह क्रीडति उत्तिष्ठतु उत्तिष्ठतु अंशा दीप्त्या सह नगरं गच्छति मञ्जुनाथः मञ्जुनाथेन सह गोविन्दः गोविन्देन सह अनन्तः अनन्तेन सह सागरः सागरेण सह आकाशः आकाशेन सह अंकितः अंकितेन सह नित्यानन्दः नित्यानन्देन सह रमेशः रमेशेन सह दिनेशः दिनेशेन सह बालकः बालकेन सह शिल्पा
शिल्पया सह मिथिला मिथिलया सह मधुरा मधुरया सह माला मालाया सह शांतला शांतलया सह रमा रमया सह मिथिला मिथिलया सह आप्ता आप्तया सह नंदिनी नंदिन्या सह अश्विनी अश्विन्या सह भास्करी भास्करया सह पार्वती पार्वत्या सह इदानीं वयं एकं अभ्यासं कुर्मः फलके शब्दत्रयं लिखितमस्ति एतेषां शब्दानां उपयोगं कृत्वा वाक्यं रचयामः यथा लक्ष्मणः रामः वनम् लक्ष्मणः रामेण सह वनं गतवान् तथैव रविः मित्रं नगरम् रविः मित्रेण सह नगरं गतवान् गोपालः शिवः संभाषणम् गोपालः शिवेन सह संभाषणं कृतवान् गोविन्दः सखी चर्चा गोविन्दः सख्या सह चर्चां कृतवान् माता पुत्री बन्धुगृहम् माता पुत्र्या सह बन्धुगृहं गतवती गतवती माता पुत्र्या सह बन्धुगृहं गतवती वदन्तु माता पुत्र्या सह बन्धुगृहं गतवती सः रमेशः कलहः सः रमेशेन सह कलहं कृतवान् लता सुमा कार्यं लता सुमया सह कार्यं कृतवती केशवः सुरेशः भोजनम् केशवः सुरेशेन सह भोजनं कृतवान् रोगी वैद्यः चिकित्सालयः रोगी वैद्येन सह चिकित्सालयं गतवान् मालिनी शारदा शाला मालिनी शारदया सह शालां गतवती हेमा पार्वती पाठः हेमा पार्वतीया सह पाठं पठितवती हेमा पार्वत्या सह पाठं पठितवती हेमा पार्वत्या सह पाठं पठितवती उत्तमम् अहम् इदानीं शब्दान् वदामि भवन्तः सह इति उपयुज्य वाक्यानि रचयन्तु गोविन्दः माधवः अभ्यासं करोति गोविन्दः माधवेन सह अभ्यासं करोति उत्तमम् अहं मित्रं सम्भाषणं करोमि अहं मित्रेण सह सम्भाषणं करोमि केशवः अरुणः कलहं करोति केशवः अरुणेन सह कलहं करोति शेखरः सुदर्शनः क्रीडति शेखरः सुदर्शनेन सह क्रीडति उत्तमम् सौरभा सुमना विहारं करोति सौरभा सुमनेन सह विहारं करोति सौरभा सुमनया सह विहारं करोति सौरभा सुमनया सह विहारं करोति मधुरा शोभा पाठं पठति मधुरा शोभया सह पाठं पठति गीता सीमा श्लोकं वदति गीता सीमया सह श्लोकं वदति निरुपमा पूर्णिमा पाकं करोति निरुपमा पूर्णिमया सह पाकं करोति राधिका सरोजा गीतं गायति राधिका सरोजया सह गीतं गायति माला अनुजा आपणं गच्छति माला अनुजया सह आपणं गच्छति तैलेन विना दीपः न ज्वलति तैलेन विना दीपः न ज्वलति आहारेण विना जीवनं कष्टम् जलेन विना मीनाः न जीवन्ति
इदानीं विना इति शब्दप्रयोगं कृत्वा एकैकं वाक्यं वदन्ति वा? भवती वदतु। जलेन विना जीवनम् अशक्यम्। जलेन विना जीवनं कष्टम्। मित्रेण विना अहं जीवितुं न इच्छामि। धनेन विना जीवनं कष्टम्। संगीतेन विना अहं न जीवामि। अहं उपनेत्रेण विना न पश्यामि। उत्तम। यदा अंधकारः भवति तदा दीपं ज्वालयामः। यदा तदा यदा अंधकारः भवति तदा दीपं ज्वालयामः। यदा बुभुक्षा भवति तदा भोजनं कुर्मः। यदा अनारोग्यं भवति तदा चिकित्सालयं गच्छामः। यदा परीक्षा अस्ति तदा पठन्ति। यदा विरामः भवति तदा प्रवासं गच्छन्ति। यदा तदा अहं वाक्यद्वयं वदामि, भवन्तः यदा तदा योजयित्वा वदन्तु। विद्युत् गच्छति, सिक्थवर्तिकां ज्वालयन्ति। यदा विद्युत् गच्छति तदा सिक्थवर्तिकां ज्वालयन्ति। सूर्योदयः भवति कमलं विकसति। यदा सूर्योदयः भवति तदा कमलं विकसति। पिपासा भवति जलं पिबतु। यदा पिपासा भवति तदा जलं पिबतु। पूजा भवति घंटानादं कुर्वन्ति। यदा पूजा भवति तदा घंटानादं कुर्वन्ति। वृष्टिः भवति बीजं वपन्ति। यदा वृष्टिः भवति तदा बीजं वपन्ति। यदा वृष्टिः भवति तदा बीजं वपन्ति। यदा वृष्टिः भवति तदा बीजं वपन्ति। सखी मिलति संभाषणं करोमि। यदा सखी मिलति तदा संभाषणं करोमि। परीक्षा समाप्यते संतोषः भवति। यदा परीक्षा समाप्यते तदा संतोषः भवति। इदानीं यदा तदा उपयुज्य वाक्यानि रचयन्तु। भवती वदतु। यदा वृष्टिः भवति तदा सस्यानि वर्धन्ते। यदा रात्रिः भवति तदा अहं निद्रां करोमि। उत्तमम्। यदा इच्छा भवति तदा अहं खादामि। यदा कार्यक्रमः भवति तदा नाट्यं करोमि। समीचीनम्। यदा संस्कृतं शृणोमि तदा आनन्दः भवति। बहु उत्तमम्। यदा मम सखी पाठं पठति तदा अहमपि पठामि। यदा सायङ्कालः भवति तदा अहं पूजां करोमि। यदा दुःखं भवति तदा अहं निद्रां करोमि। यदा खेदः भवति तदा नृत्यं करोमि। यदा सूर्योदयः भवति तदा अहम् उत्तिष्ठामि। यदा शनिवासरः भवति तदा अहं देवालयं गच्छामि। यदा धनं न भवति तदा जीवनं कष्टम्। यदा मनुष्यं कष्टम् आप्नोति तदा सः दैवं स्मरति। यदा मनुष्यस्य कष्टं भवति तदा सः दैवं स्मरति। यदा कार्यक्रमः भवति तदा अहं गायामि। यदा सूर्यास्तं भवति तदा दीपं ज्वालयन्ति। यदा सूर्यास्तः भवति तदा दीपं ज्वालयन्ति। यदा सूर्यास्तः भवति तदा दीपं ज्वालयन्ति। यदा दुःखः भवति तदा रोदनं करोमि। यदा दुःखं भवति तदा रोदनं करोमि। यदा दुःखं भवति तदा रोदनं करोमि। यदा सायंकाले भवति तदा अहं क्रीडामि। यदा सायंकालः भवति तदा क्रीडामि। यदा सायंकालः भवति तदा अहं क्रीडामि। अहम् इदानीम् एकां कथां वदामि, सर्वे सावधानेन शृण्वन्तु। रामपुरे
सुब्रह्मण्यशास्त्री इति कश्चन गृहस्थः आसीत्। तस्य पत्नी शांता। तौ द्वौ अपि सर्वदा गृहे कलहं कुरुतः स्म। एतेन पार्श्वगृहस्थाः सर्वे बहु कष्टम् अनुभवन्ति स्म। एकदा तं ग्रामं कश्चन योगीश्वरः आगतवान्। सः सिद्धिं प्राप्तवान् इति वार्ता सर्वत्र प्रसृता। तदा शांता तत्र गत्वा योगीश्वरं दृष्टवती। सा वदती, भोहो महात्मन्, अस्माकं गृहे सर्वदा कोलाहलः भवति। एतेन अहं बहु कष्टम् अनुभवामि। पार्श्वे सर्वे जनाः माम् उपहसन्ति। अतः एतस्य निवारणं कृपया वदतु इति। तदा योगीश्वरः नेत्रे निमील्य किञ्चित् कालम् उपविष्टवान्। अनन्तरम् उक्तवान्, भद्रे चिन्तां न करोतु, एतस्य परिहारम् अहं वदामि। अहं भवत्यै दिव्यं जलं ददामि। भवती गृहं गत्वा एतद् जलं पत्युः आगमनात् पूर्वं मुखे स्थापयित्वा उपविशतु। अनन्तरं योगीश्वरः जलं दत्तवान्। शांता गृहं गतवती, पत्युः आगमनात् पूर्वं जलं मुखे स्थापयित्वा उपविष्टवती। सायंकाले सुब्रह्मण्यः सर्वाणि कार्याणि समाप्य गृहम् आगतवान्। यदा गृहम् आगतवान् तदा शांता तस्मै पानीयं दत्तवती। पानीयं पीत्वा सः कोपेन उक्तवान्, एतत् किं पानीयं वा, एतत् पातुमेव न शक्यते। अनन्तरं सः बहिः गतवान्, उपविष्टवान्। यद्यपि शांतायाः कोपः आगतः तथापि सा मौनम् उपविष्टवती, यतः तस्याः मुखे योगीश्वरेण दत्तं दिव्यं जलम् आसीत्। एवमेव कानिचन दिनानि अतीतानि। तेषां गृहे कोलाहलः एव न श्रूयते स्म। एतेन पार्श्वगृहस्थाः सर्वे सन्तोषम् अनुभवन्ति स्म। एकमासानन्तरं योगीश्वरेण दत्तं जलं समाप्तम्। अनन्तरं शांता योगीश्वरस्य समीपं गतवती, उक्तवती, भोः स्वामिन्, जलं सर्वं समाप्तम् अस्ति, अतः पुनः दिव्यं जलं ददातु इति। तदा योगीश्वरः मन्दहासपूर्वकम् उक्तवान्, भद्रे, मया दत्तं जलं सामान्यजलमेव। भवती यदा जलं पूरयित्वा उपविशति स्म तदा किमपि वक्तुं न शक्नोति स्म। एतेन भवत्याः पतिः अपि किमपि वक्तुं न शक्नोति स्म। यथा एकेन हस्तेन करताडनं न भवति तथा एकेन अपि कलहं कर्तुं न शक्यते। तथा एव अहं श्रेष्ठः, अहं श्रेयान् इत्यपि स्पर्धा अपि न भवति। एतेन गृहे शान्तिः भवति। योगीश्वरस्य एतद् वचनं श्रुत्वा सन्तुष्टा शांता गृहं प्रत्यागतवती। कथायाः अर्थं ज्ञातवन्तः किल? धन्यवादः। नमो नमः। नमो नमः। नमो नमः। संस्कृतभाषाशिक्षणे सर्वेषां स्वागतम्। पूर्वतनपाठे वयं यदा तदा इत्यस्मिन् विषये अभ्यासं कृतवन्तः। इदानीं पुनः किञ्चित् अभ्यासं कुर्मः। यदा सूर्योदयः भवति तदा कमलं विकसति। यदा अहम् अमेरिकादेशं गतवती तदा नयागर जलपातं दृष्टवती। यदा अहं छात्रा आसम् तदा संस्कृतं पठितवती। अहं वाक्यं वदामि, भवन्तः यदा तदा इति योजयित्वा वदन्तु। मेघाः भवन्ति, मयूराः नृत्यं कुर्वन्ति।
यदा मेघाः भवन्ति तदा मयूराः नृत्यं कुर्वन्ति कोलाहलः भवति आरक्षकाः आगच्छन्ति यदा कोलाहलः भवति तदा आरक्षकाः आगच्छन्ति आरक्षकः आगच्छति चोरः धावति यदा आरक्षकः आगच्छति तदा चोरः धावति वसन्तकालः भवति कोकिलः गायति यदा वसन्तकालः भवति तदा कोकिलः गायति सूर्योदयः भवति अन्धकारः नश्यति यदा सूर्योदयः भवति तदा अन्धकारः नश्यति परीक्षा भवति छात्रः मन्दिरं गच्छति यदा परीक्षा भवति तदा छात्रः मन्दिरं गच्छति जन्मदिनम् अस्ति नूतनवस्त्रं धरति यदा जन्मदिनम् अस्ति तदा नूतनवस्त्रं धरति विद्युत् गच्छति तैलदीपं ज्वालयति यदा विद्युत् गच्छति तदा तैलदीपं ज्वालयति अतिथिः आगच्छति माता मधुरं करोति यदा अतिथिः आगच्छति तदा माता मधुरं करोति शुनकः भषति चोरः धावति यदा शुनकः भषति तदा चोरः धावति इदानीं यदा तदा इति उपयुज्य वाक्यानि वदन्ति वा भवती वदति वा यदा प्रातःकालः भवति तदा अहं पूजां करोमि अन्यः कः वदति भवती वदति वा यदा शिरोवेदना भवति तदा अहं शयनं करोमि उत्तमम् यदा विरामः अस्ति अहं सखीगृहं गच्छामि उत्तमम् भवती वदतु यदा उत्सवः भवति तदा अहं मधुरं खादामि उत्तमम् भवान् वदति वा यदा अहं शालां गच्छामि तदा पाठं पठामि अद्य कः वासरः अद्य सोमवासरः एषा अद्यतनपत्रिका एषा अद्यतनपत्रिका अद्यतनपत्रिकां पठितवती वा आम् पठितवती अद्यतनपत्रिकायां कः विशेषः अस्ति प्रधानमन्त्री विदेशं गतवान् ओहो अद्यतनगृहपाठं लिखितवान् वा आम् लिखितवान् उत्तमम् अद्य अद्यतन अद्यतन अद्यतनबालकाः श्वस्तनपौराः अद्यतनबालकाः श्वस्तनपौराः श्वस्तनकार्यम् अद्य एव चिन्तयतु श्वस्तनकार्यम् अद्य एव चिन्तयतु श्वस्तनगृहपाठम् अद्य एव लिखतु श्वस्तनगृहपाठम् अद्य एव लिखतु अद्य अद्यतन अद्य अद्यतन श्वः श्वस्तन श्वस्तन श्वस्तनकार्यं श्वस्तनगृहपाठः श्वस्तन ह्यस्तनपत्रिकायां संस्कृतकथा आसीत् ह्यस्तनपत्रिकां पठितवान् वा ह्यस्तन ह्यः ह्यस्तन अद्य अद्यतन ह्यस्तनगृहपाठं लिखितवती वा आम् लिखितवती ह्यस्तन वदन्तु अद्यतन अद्यतन श्वस्तन श्वस्तन ह्यस्तन ह्यस्तन इदानीं ह्यस्तन अद्यतन श्वस्तन इति उपयुज्य वाक्यानि वदन्ति वा भवती वदतु अद्यतन अल्पाहारे मिष्टान्नम् आसीत् उत्तमं भवती वदतु पत्रिकायां
ह्यस्तनकथाम् अहं न पठितवती। ह्यस्तनपाठम् अहं न पठितवती। उत्तमम्। ह्यस्तनपाठः उत्तमः आसीत्। उत्तमम्। भवान् वदतु। अहम् अद्यतनपत्रिकां पठितवान्। उत्तमम्। भारतदेशस्य पूर्वतननाम आर्यावर्तः। लाल बहादुर शास्त्री भारतस्य पूर्वतन प्रधानमंत्री। विवेकानंदस्य पूर्वतन नाम नरेन्द्रः। पूर्वतन नाम नरेन्द्रः। भवान् वदतु। गौतम बुद्धस्य पूर्वतन नाम सिद्धार्थः। भवती वदतु। मुंबई नगरस्य पूर्वतन नाम बॉम्बे। उत्तमम्। चेन्नई नगरस्य पूर्वतन नाम मद्रास। इदानींतन बालाः बहु चतुराः भवन्ति। इदानींतन युवकाः परिश्रमं न कुर्वन्ति। इदानींतन महिलाः सर्व क्षेत्रेषु कार्यं कुर्वन्ति। इदानीं इदानींतन इति उपयुज्य वाक्यानि वदन्ति वा? इदानींतन काले राजशासनं नास्ति। इदानींतन काले शिक्षणार्थं बहु व्ययी कुर्वन्ति। उत्तमम्। इदानींतन कार्यालये संगणकानि भवन्ति। इदानींतन काले अरण्यनाशः अधिकः भवति। भवान् वदतु। इदानींतन काले जनाः गोपालनम् अधिकं न कुर्वन्ति। पूर्वतन इदानींतन पूर्वतन इदानींतन। पूर्वतन इदानींतन। पूर्वतन काले पत्रिकाः न आसन्। इदानींतन काले सर्वत्र पत्रिकाः सन्ति। पूर्वतन इदानींतन। पूर्वतन काले यंत्रस्य उपयोगः अधिकः न आसीत्। इदानींतन काले सर्वे यंत्रस्य उपयोगं कुर्वन्ति। इदानीं पूर्वतन इदानींतन इति उपयुज्य वाक्यानि वदन्तु। भवन्तः वदन्ति वा? पूर्वतन काले शुद्धवायु आसीत्। उत्तमम्। इदानींतन काले संस्कृतशिक्षणपद्धति उत्तमा अस्ति। उत्तमम्। भवती वदतु। पूर्वतन काले राजशासनम् आसीत्। भवती वदतु। इदानींतन काले आधुनिकशिक्षणम् अस्ति। पूर्वतन काले संस्कृतस्य उपयोगः अधिकः आसीत्। उत्तमम्। अद्य अहम् अत्र अस्मि। गतदिने अहम् मैसूर नगरे आसम्। गतदिने। गतसप्ताहे मम परीक्षा आसीत्। गतमासे मम सख्याः विवाहः आसीत्। गतवर्षे मम सहोदरः विदेशं गतवान्। गतवर्षे, गतमासे, गतसप्ताहे, गतदिने। गत इति उपयुज्य वाक्यानि वदन्ति वा? भवान् वदति। गतदिने अहं चलनचित्रं दृष्टवान्। तमम्। भवान् वदतु। गतसप्ताहे मम गृहे पूजा आसीत्। तमम्। गतवर्षे वर्ल्ड कप आसीत्। भवान् वदतु। गतमासे मम विद्यालये स्पर्धा आसीत्। गतदिने मम ज्वरः आसीत्। भवती वदति। गतसप्ताहे अहं देवालयं गतवती। गतसप्ताहे मम विद्यालये परीक्षा आसीत्। गतदिने अहं ग्रन्थालयं गतवती। गतसप्ताहे मम माता अस्वस्था आसीत्। गतसप्ताहे मम सख्याः जन्मदिनम् आसीत्। गतसप्ताहे। आगामी सप्ताहे मम जन्मदिनं भविष्यति। आगामी। आगामी मासे दीपावली भविष्यति। आगामी मासे दीपावली भविष्यति। आगामी वर्षे नागेशः चंद्रलोकं गमिष्यति। आगामी वर्षे। आगामी वर्षे। आगामी सप्ताहे। आगामी मासे। आगामी।
अहम् शब्दद्वयं वदामि उपयुज्य आगामी योजयित्वा वाक्यं वदन्तु आगामी सप्ताहः दुर्गा पूजा आगामी सप्ताहे दुर्गा पूजा भविष्यति उत्तमम् आगामी मासः परीक्षा आगामी मासे परीक्षा भविष्यति वर्षम् निर्वाचनम् आगामी वर्षे निर्वाचनम् भविष्यति मासः गृहे विवाहः आगामी मासे गृहे विवाहः भविष्यति सप्ताहः महती वृष्टिः आगामी सप्ताहे महती वृष्टिः भविष्यति मासः वृष्टिः न भवति आगामी मासे वृष्टिः न भविष्यति इदानीम् आगामी इति शब्दस्य उपयोगं कृत्वा वाक्यानि वक्तव्यानि के वदन्ति वा के वदन्ति के वदन्ति ओ सर्वे सिद्धाः भवति वदतु आगामी मासे मम विद्यालये उत्सवः भविष्यति उत्तमं भवति वदतु आगामी मासे मम जन्मदिनं भविष्यति आगामी वर्षे निर्वाचनं भविष्यति आगामी जन्मनि अहम् संस्कृतपण्डिता भविष्यामि अस्मिन् जन्मनि अपि भविष्यति आगामी सप्ताहे अहम् प्रवासार्थं विदेशं गमिष्यामि आगामी मासे मम सख्याः जन्मदिनम् अस्ति आगामी मासे मम भ्राता विदेशं गमिष्यति आगामी मासे मम परीक्षा भविष्यति ओ आगामी मासे मम गृहे कार्यक्रमः भविष्यति आगामी संवत्सरस्य नाम तारणः तमम् आगामी जन्म अस्ति वा न इति अहं न जानामि न जानाति आगामी सप्ताहे मम गृहे पूजा भविष्यति उत्तमम् अद्य अहं मन्दिरं गतवती तत्र पूजा प्रचलति स्म पूजा प्रचलति स्म अनन्तरम् उद्यानं गतवती उद्यानं तत्र बालकाः क्रीडन्ति स्म बालकाः क्रीडन्ति स्म बालिकाः गायन्ति स्म बालिकाः गायन्ति स्म ज्येष्ठाः सम्भाषणं कुर्वन्ति स्म ज्येष्ठाः सम्भाषणं कुर्वन्ति स्म एकः युवकः लिखति स्म एकः युवकः लिखति स्म केचन पठन्ति स्म गच्छति गच्छति स्म गच्छति गच्छति स्म पठति पठति स्म लिखति लिखति स्म खादति खादति स्म उत्तिष्ठति उत्तिष्ठति स्म उपविशति उपविशति स्म हसति हसति स्म गच्छति गच्छति स्म करोमि करोमि स्म पठामि पठामि स्म अहम् अद्य पठामि स्म तदा विद्युत् गता अहं पठामि स्म विद्युत् गता अहं मार्गे गच्छामि स्म एक सर्पं दृष्टवती गच्छामि स्म पठामि स्म लिखामि लिखामि स्म वदामि वदामि स्म हसामि हसामि स्म उत्तमम् गच्छति गच्छति स्म गच्छति स्म गच्छति इति वर्तमानकालस्य क्रियापदम् अस्ति अत्र स्म इति शब्दस्य योजनेन भूतकालस्य अर्थः भवति गच्छति गच्छति स्म पालयति पालयति स्म रामः राज्यं सम्यक् पालयति स्म अनुश्री बाल्ये बहु रोदनं करोति स्म नागेशः बाल्ये बहु क्रीडति स्म
तानसेनः सम्यक् गायति स्म पठति स्म लिखति स्म स्म इति शब्दस्य योजनेन भूतकालस्य अर्थः भवति करोमि स्म लिखामि स्म गच्छन्ति स्म सर्वम् अहम् इदानीं वाक्यं वदामि तत्र स्म इति योजयित्वा पुनः तद्वाक्यं वदन्तु भोजः धारानगरं पालयति भोजः धारानगरं पालयति स्म तमं ब्रिटिश जनाः भारते शासनं कुर्वन्ति ब्रिटिश जनाः भारते शासनं कुर्वन्ति स्म हरिश्चन्द्रः सर्वदा सत्यं वदति हरिश्चन्द्रः सर्वदा सत्यं वदति स्म माता उपदेशं करोति माता उपदेशं करोति स्म पिता पूजां करोति पिता पूजां करोति स्म बाल्ये वयं क्रीडामः बाल्ये वयं क्रीडामः स्म सैनिकाः युद्धं कुर्वन्ति सैनिकाः युद्धं कुर्वन्ति स्म उत्तमम् वयं सर्वदा क्रीडामः वयं सर्वदा क्रीडामः स्म वयं सर्वदा निद्रां कुर्मः वयं सर्वदा निद्रां कुर्मः स्म उत्तमम् अहम् इदानीम् एकां कथां वदामि सावधानेन शृण्वन्तु पूर्वं कलिङ्गदेशे सत्यगुप्तः नाम एकः महाराजः आसीत् तस्य पुत्रः कमलापीडः अतीव बुद्धिमान् चतुरः किन्तु सः बहु अहंकारी आसीत् सः महाराजमपि उपहसति स्म हमेव पण्डितः इति पुत्रस्य स्वभावं दृष्ट्वा महाराजः बहु दुःखितः आसीत् महाराजस्य बहु दुःखमस्ति किमर्थं मम पुत्रः बहु अहंकारी अस्ति इति महाराजस्य दुःखम् आसीत् कदाचित् राजकुमारः महाराजसमीपम् आगत्य पृष्टवान् अस्माकं समीपे महत् सैन्यम् अस्ति सैन्यस्य का आवश्यकता वृथा धनव्ययः भवति इति तदा महाराजः वदति पुत्रं वदति युद्धकाले सैन्यस्य बहु आवश्यकता अस्ति सैन्यस्य पोषणार्थं धनव्ययं कुर्मः चेत् हानिः नास्ति युद्धकाले सैन्यस्य आवश्यकता अस्ति इति अनन्तरं राजकुमारः वदति युद्धकाले यदि धनं दद्मः बहवः सैनिकाः लभ्यन्ते इदानीं सैन्यपोषणस्य आवश्यकता नास्ति इति तदा महाराजः किमपि न वदति तस्मिन् दिने रात्रौ महाराजः पुत्रम् आह्वयति किञ्चित् आहारं स्वीकरोति एकत्र स्थापयति महाराजः पुत्रं वदति काकान् आह्वयतु तदा राजकुमारः वदति किं भवान् मूर्खः वा रात्रिसमये काकाः आगच्छन्ति वा इति पृच्छति तदा महाराजः वदति अन्नं दत्तं चेतपि यथा रात्रिसमये काकाः न आगच्छन्ति तथा युद्धकाले धनं दद्मः चेतपि सैनिकाः न लभ्यन्ते सैन्यस्य पोषणार्थं धनं व्यर्थं न भवति इति वदति तदा राजकुमारस्य दुःखं भवति राजकुमारः स्वस्य अविवेकं ज्ञातवान् पितुः समीपे
क्षमां प्रार्थितवान्। सर्वे कथायाः अर्थं ज्ञातवन्तः वा? आम्, ज्ञातवन्तः। धन्यवादाः। नमो नमः। नमो नमः।